पुष्पमालापतकं सद्यो माञ्छङ्गरवादैरदतं काञ्चनं शुक्लधान्य चण्डे सिद्धरूपा शिव शिव गृहिणी शङ्करे सर्वमाता दुर्गा श्यामा सुभद्रा रतिधुतिकमला रेवते रुक्मिणीश्च रम्भा मीना यशोदा सुरपतिवनिता वैष्णवे वेदमाता सर्वा सौभाग्यवत्या सकलगुणयुता दुर्वन्दे मङ्गलम्। ॐ करुणेयमारम्भे घटस्य जलसुधरणं। ॐ गङ्गाय नमः जमुनाय नमः सरस्वती नमः नर्मदाय नमः तुङ्गभद्राय नमः जलबिम्बाय रुक्मिणीरूपाय धीमहि तन्नो जलं प्रचोदयात्। अङ्ग प्रणवङ्ग पुरीतं त्रयङ्ग त्रिमुखं कुशमण्डितं तिला तुलसी समायुक्तं दर्भात त्रिवंश्रितं साक्षाते चन्दनपीतं ताम्रपात्रं मृतः परं संकल्प पूर्वमुखमाश्रितं संकल्प विधिमाचरे माचरे देवता शरीरमार्जने विनियोगं देवो शान्ति पृथिवी शान्ति अन्तरिक्ष शान्ति शान्तिरेव शान्ति अष्टपातकनाशिनी वा श्री विष्णु शरणमात्रेण सर्वपापः प्रमुच्यते। ॐ अपवित्र पवित्र वा सर्वविष्णुगत विभाज स्मरित पुण्डरीकाख्यं व्याभन्तरे सुजे पापाहं पापकर्माहं पापात्मं पापसंभव त्राहि मं पुण्डरीकाख्यं सर्वपापो हरो हरि सर्वक्लेशो हरो हरि सर्वदुःख हरो हरि। संकल्प किए करिए ଆଉ ଗୁଆ କିଏ ଆଣିବେ? अङ्ग वटमन्त्रस्य तृणबिन्दरुच्यनुष्ठापधन्वरिं वटृते देवता स्वाहा सत्ते भवतो धारणे विनियोगं तं ब्रह्मा तं विष्णु तं रुद्र प्रजापते त्वमेव नाथ जगन्नाथ वटुरूपं। अङ्गतवशे कुसुमश्यामं पद्माभे पितवासि सङ्गतं ममालिनि कृष्णं गायतं नास्ति लाभते संकृतिते संजयते संपराजय। ये सब देवरुदे श्याम पास করছি। ମାଗିକି ଉପାସ କରୁଛନ୍ତି, ଗୁଆ ରଖିବାର ପଚାର ସେଇଠୁ ମାଗିକି ସେଇଦିନ କତିରୁ ସେ ଓଷା କରୁଛୁ। ଗୁଆଟା ମେନ୍ ନା, ଗୁଆ ରଖିଲେ କଣ ହେଲା? ଓଷା କରୁଛ ଗୋଟେ ଡବା ରଖିଦେଇକି ସେଇ ଗୁଆଟା ଯେତେ ବର୍ଷ ହେଲା କଲଣି ସେତେ ବର୍ଷ। ଅତ ସେ କୁସୁମ ଶ୍ୟାମ ଗୁଆ।